नमः सभायै। ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं दियामुते मां कस्मै देवाय हविषा विधेमा। ॐ पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। नमः सभायै। मम नाम डॉक्टर वै सुरेशः। GSF ग्लोबल संस्कृतं फोरम संस्थायाः तेलंगाना प्रान्तस्य कन्वीनर अस्मि। अस्माकं प्रार्थनाम् अङ्गीकृत्य अद्य अत्र अत्र समागतेभ्यः आचार्येभ्यः पंडितेभ्यः शोधछात्रेभ्यः श्रोतृभ्यः सर्वेभ्यः ग्लोबल संस्कृतं फोरम तेलंगाना पक्षतः नमस्कारान् समर्पयामि। अस्माकं पुरतः अस्ति अद्य कार्यक्रमस्य मुख्य वक्ता विशिष्ट वक्ता डॉक्टर एल लिंगंपल्ली गंगा नरसय्य महोदयः। इदानीं वक्तुः परिचयः अहं करोमि। अयं महोदयः तेलंगाना राज्ये राजन्न सिरिसिल्ला जिल्लायां चंदुर्ति मंडले लिंगंपेट ग्रामे जन्म अजायत। आबाल्यात् अयं महोदयः श्री राजराजेश्वर संस्कृत महाविद्यालये संस्कृत माध्यमेन सप्तम कक्षातः स्नातकोत्तर पर्यन्तं स्नातक पदवीं तत्र प्राप्तवान्। तत्र एव अधीतवान्, सम्यक् पठितवान्। पश्चात् उस्मानिया विश्वविद्यालये संस्कृत विभागे MA संस्कृतं पठितवान्। अपि च विद्यावारिधिं PhD अपि अकरोत्। इदानीं महोदयः लिंगंपल्ली गंगा नरसय्य महोदयः अहर्निशं भगवद्गीतायाः प्रचारं करोति। गत 5 वर्षेभ्यः निजाम महाविद्यालये संस्कृत अध्यापक रूपेण कार्यं करोति। अयं महोदयस्य जीवित लक्ष्यं किम् इत्युक्ते भगवद्गीतायाः प्रचारः करोति, भारतीय संस्कृतेः रक्षणा करोति, प्रचारं करोति। अहर्निशं संस्कृत भाषायाः प्रचारः, भगवद्गीतायाः प्रचारः अहर्निशं करोति। इदानीं महोदयं तानहं सविनयं प्रार्थये अत्र आगत्य भगवद्गीतायां 16 अध्यायं दैवासुर संपद् विभाग योगम् इति विषयम् अधिकृत्य अस्मान् प्रबोधयन्तु इति सविनयं प्रार्थये। नमस्कारः। नमस्सभायै। इदानीं क्षम्यताम्। इदानीं वक्तुः वैशिष्ट्यं वक्तुं डॉक्टर श्री राजेन्द्र प्रसाद महोदयं तानहम् अत्र आह्वयामि। नमस्कारः महोदय। इदानीम् अत्र समागतवान् 95 न्यूस् प्रति। महोदयस्य वैशिष्ट्यं किम् इत्युक्ते संस्कृत भगवद्गीता श्लोकान् सम्यक्तया उच्चैः गातुं शक्नोति, गानं करोति। अपि च संस्कृतेन एव सर्वेषामपि भगवद्गीता श्लोकानां व्याख्यानं भाष्यं च कर्तुं सः समर्थः अस्ति। इदानीम् अहं महोदयं प्रार्थयामि यत् भगवद्गीता श्लोकान् सम्यक्तया श्रावयित्वा गानं कृत्वा तेषां सर्वेषामपि श्लोकानां भाष्यं व्याख्यानं च संस्कृतेन कृत्वा अस्मान् सर्वानपि मण्डयन्तु, तोषयन्तु, अलङ्कुर्वन्तु। संस्कृतेन व्याख्यानम् एतावत्पर्यन्तं भगवद्गीताम् अधिकृत्य प्रायः तेलङ्गानाराज्ये केऽपि स्वल्पाः जनाः कृतवन्तः, केऽपि न कृतवन्तः इत्यपि वक्तुं शक्नुमः। इदानीं प्रथमवारं भगवद्गीता श्लोकानां पठनं, तस्य व्याख्यानं संस्कृतेन भवति। वयं श्रुत्वा ज्ञानं प्राप्नुयामः। धन्यवादः महोदय। प्रार्थयामि आरम्भं कुर्वन्तु इति। नमस्सभायै। अंजनानंदनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लंका भयंकरं। नमस्सभायै। सर्वेभ्यः साहित्याभिलाषिभ्यः हैन्दवधर्म अवलम्बिभ्यः प्रिय भगवद्बन्धुभ्यश्च कृतेपि मम हार्दिक नमः कुसुमाञ्जलिः। मम नाम डॉक्टर लिंगंपल्ली गंगा नरसय्य। आदौ आत्मपरिचयवाण्यामेव सुरेशमहाभागाः प्राकटयन्।
इदानीम् अहं भगवद्गीता ग्रन्थमेव वैशेषिकग्रन्थतया स्वीकृत्य तस्यां भगवद्गीतायामपि दैवासुरसम्पद्विभागयोगो नाम अध्यायमेव संलक्ष्य अधिगृह्य कतिपय वैशेषिक भक्तिप्रबोधकान् श्लोकानेव उद्गृह्य तेषां श्लोकानां व्याख्यानमपि साङ्गीतिकशैल्यां गानेन प्रदातु कामो भवामि। भगवद्गीतायां दैवासुरसम्पद्विभागयोगः नाम अयम् अध्यायः अत्यन्त आध्यात्मिक भक्तिज्ञानप्रदो विद्यते। गीतायाः वैशिष्ट्यम् एकेन वचसा नाम प्रवक्तव्यं नाम अगण्यम् अनन्तं निरुपमानं विद्यते, परन्तु यथाशक्तिः अस्माकं साध्यं सम्भूत तावता प्रभावेन वयं भगवद्गीतायाः माहात्म्यम् अधिज्ञातुम् अपि च आचरितुमेव पठनेन वा श्रवणेन वा नो चेत् उपदेशेन वा शिक्ष्यामः इति अहं मन्ये। इदानीं वास्तविकविषयं प्रति नाम वयं सर्वे गच्छेम एव। गीतायां षोडशोऽध्यायः नाम दैवासुरसम्पद्विभागयोगो नाम अध्यायः योऽस्ति वा सः अध्यायः इदानीम् आरभ्यते। भगवन् नाम श्रीकृष्णपरमात्मा भक्तम् अर्जुनम् उद्दिश्य इतः पूर्वमेव प्रोक्त अध्यायाः इवैव एतम् अध्यायमपि अधिकृत्य एतस्मिन् अध्याये संस्थितान् विषयानपि अधिकृत्य श्रीकृष्णपरमात्मा अर्जुनम् अनेकधा उपादिशत्। एतस्मिन् अध्याये दैवांशे सञ्जातवतां लक्षणानि कथं विद्यन्ते, एवमेव असुरांशे सञ्जातवतां दुर्जनानां लक्षणानि कथं विद्यन्ते इत्येतौ द्वौ विषयावधिकृत्य श्रीकृष्णः अर्जुनम् अत्र अवदत्। श्रीभगवानुवाच नाम अत्र परमात्मा श्रीकृष्णः अवोचत् भक्तम् अर्जुनं प्रति इति अर्थः। अभयं सत्त्व संशुद्धिः ज्ञानयोग व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्याय स्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम् तेजक्षमा धृतिशौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत। अत्र इति एतेषां त्रयाणां श्लोकानां भावः एवं विद्यते। भारत नाम अर्जुन शृणोतु, दैवांशे सञ्जातवन्तः ये विद्यन्ते वा तेषां दैवी स्वभावः इत्थं प्रकारेण वर्तते। अधस्तात् मया उपदिश्यते, शृणोतु। दैवांशे सञ्जातवतां लक्षणानि एतानि। तेषु निर्भीतिर्विद्यते, अपि च सत्व स्वभावोऽपि वर्तते, शारीरक मानसिक वाचसिक शुद्धिरपि विद्यते, त्रैकरण्य शुद्धिरपि वर्तते। एवमेव तेषु ज्ञानभावोऽपि वर्तते, अपि च स्वकीय जीवनम् इतरेषामुपरि आधारीकरण स्वभावोऽपि न वर्तते, स्वयं व्यवस्था वर्तते तेषु। इत्थमेव दानस्वभावः त्यागबुद्धिरपि विद्यते। वस्तुरूपेण वा धनरूपेण वा वाग्रूपेण वा दानस्वभावोऽपि सुमहान् वर्तते। दमश्च नाम शारीरकनिग्रहः दमः, मानसिकनिग्रहः शमः, उभौ निग्रहावपि पुष्कलौ वर्तेते नाम दैवांशे सञ्जातेषु। इत्थमेव दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्। स्वाध्यायो नाम वेदादिशास्त्राणाम् अध्ययनं यदस्ति वा तदेव स्वाध्यायः इति कथ्यते। स्वविषय एव स्वाध्यायः इति
अत्र प्रथितोऽस्ति तप आर्जवं द्वन्द्वसहनं तपः द्वन्द्वविषयसहनात्मकं तपो यद्वा तदपि दैवज्ञेषु वर्तते अन्ते आर्जवं नाम इतर अनेक विषयेषु दैवसम्बन्धविषयेषु दैवांशसम्भूतवतां निपुणतापि विद्यते अहिंसा सत्यमक्रोधः नाम इतरप्राणिषु कारुण्यभावः विद्यते हिंसेतर कारुण्यभावो विद्यते अक्रोधः नाम क्रोधरहित शान्तिर्धि विद्यते पुनः सत्यवाक्पालनस्वभावं विद्यते नाम सत्याचरणस्वभावोऽपि वर्तते वाक्षु वा चेष्टासु वा क्रियासु वा एवमेव त्यागः नाम आत्मत्यागमपि कर्तुम् अग्रे एव गमिष्यन्ति दैवांशीयाः इत्थमेव शान्तिस्वभावः सहज एव तेषु अन्ते पैशुनभावः नाम अहं सर्वेषां पूजनीयोऽस्मि इत्याख्य आलोचना एव न वर्तते अहं निराडम्बरः सर्वजनैः सह सर्वजनेषु अहमपि एक साधारणजनः इत्याख्य निरहङ्कारभाव एव पैशुनभावः अपैशुनभावोऽपि तेषु वर्तते इतोपि किं नाम दयाभूतेष्वलोलुप्त्वं नाम सर्वभूतेषु दया विद्यते कारुण्यस्वभावः वर्तते अपि च व्यापाररहित सर्वप्राणी मैत्री कौशल्यमपि विद्यते पुनः मार्दवं ह्रीरचापलं नाम लज्जाभावोऽपि वर्तते युक्तायुक्तविषयेषु पुनः मार्दवस्वभावः मृदुस्वभावोऽपि वर्तते पुनः निश्चलवृत्तिरपि सुगन्या एव विद्यते अगन्या सुगन्या एव विद्यते एवमेव तेजोपि वर्तते नाम प्रकाशक स्थितिरपि वर्तते धैर्यमपि विद्यते नाम निर्भीतिर्विद्यते क्षमा नाम सहनस्वभावोऽपि सहनगतिशीलता च विराजमाना एव वर्तते अपि च अर्थरहितदुरभिमानं न वर्तते ये ते उत्कृष्ट सर्वे गुणाः केवलं दैवांशे एव सञ्जातवत्स्वेव सुपुष्कलाः नैरन्तर्य भावाः भाविनः इति अत्र विद्यते भारत दैवांशे सञ्जातवतः जनस्य प्रमुखलक्षणानि उपर्यहं प्रोक्तप्रकारेणैव विद्यन्ते तानि सर्वाणि दैवलक्षणानि इदानीं आसुरलक्षणानि कथयिष्यामि दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्था सम्पदमासुरीं पार्थ सम्पदमासुरीं राक्षसांशि आसुरांशि संजातवन्तः ये विद्यन्ते वा ते सर्वेपि दुर्जनाः असन्तः दुर्मतयः तेषां स्वरूपाणि एतादृंशि वर्तन्ते गर्वभावो वर्तते दम्भभावोऽपि वर्तते अपि च काठिन्यं विद्यते पुनः पारुष्य व्यवहारशैलिरपि वर्तते पुनः दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्था सम्पदमासुरीं नाम तेषु अर्थरहित सातत्य क्रोधोऽपि वर्तते कोपमेव प्रदर्शयन्तो वर्तते इतरेषु यदा कदापि नाम अवसरविषयेपि अनवसरविषयेपि कारणेन निष्कारणेनापि क्रोधमेव प्रदर्शयन्तो विद्यन्ते अनेक लोक अपकार लक्षणान्येव आसुर जनानां विद्यन्ते पुनः द्वौ भूतसर्गौ लोकेऽस्मिन् दैव असुर एव च दैवो विस्तरश प्रोक्तः आसुरं पार्थ मे शृणु पार्थ एतावत्पर्यन्तमहं दैवसम्बन्धविषयान् दैवांशे सञ्जातवतां विषयानेव अधिकृत्य कथयन् आगच्छम् एतस्मिन् अध्याये इतः पूर्वम् अहं प्रोक्त अध्यायेष्वपि दैवी विषयानेव
प्रोक्तवान् आगच्छम् इदानीन्तन एतत् सन्दर्भेऽहं विशिष्य आसुरजनाः आसुरांशे सञ्जातवन्तः ये सन्ति वा तेषां लक्षणान्येवाधिकृत्य अहम् उद्घोषयन् आगच्छामि। उद्घोष यतो मम वचांसि आसुरजना सम्बद्धानि एकाग्रता मनस्कः सन् शृणोतु। एकाग्रीकृत्वा एकाग्रमनस्कः सन् शृणोतु। दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता माशु च माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव। पाण्डव शृणोतु, भवान् दैवांशे एव सञ्जातकारणात् भवान् दुःखं मास्तु सम्प्राप्नुयात्। किमर्थं नाम सांसारिक परिस्थितिम् आलक्ष्य सांसारिकजीवनेन अधोगतिं सम्प्राप्स्यामि वा नो चेत् ऊर्ध्वगतिं सम्प्राप्स्यामि वा, अहं मोक्षाय कृते भूमिकावान् भूयासं वा न भूयासं वा इति भवान् चिन्तयन् मास्तु विद्यतां। तादृक् चिन्तया एव मास्तु विद्यतां। दैवी सम्पद्विमोक्षाय दैवमार्गः यो विद्यते वा अवश्यं सो दैवमार्गः मोक्षाय कृते एव मार्गी कर्ता वर्तते। एवमेव आसुरीमार्गः यो विद्यते वा सो मार्गः अवश्यम् अधोगतिं प्रत्येव सो मार्गः नेता वर्तते। तस्मात् कारणात् भवान् आसुरीमार्गं विहाय दैवीमार्गमेव निर्वाचयतु आत्मनः श्रेयसे कृते। इदानीं वदामि, एतां दृष्टि एतां दृष्टिमनुष्टभ्यः नष्टात्महानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः क्षयाय जगतो हिताः। दुर्जनाः दौर्भाग्यकर न्यून सांकुचित्तिक दृष्टिमेव अवलम्बयन्ति। तां दृष्टिमेव आश्रित्य तस्यां दृष्टावेव ते विलीनाभूताः वर्तन्ते। दुर्दृष्टौ विलीनी भूत्वा ते इत्थं प्रवर्तमानाः वर्तन्ते। कथं नाम नष्टबुद्धयोपि विद्यन्ते, अल्पाचार व्यवहाराः अपि वर्तन्ते, संस्कारिणोपि वर्तन्ते। तथा ते सन्तः प्रपञ्चं विनाशयितुं यानि कर्माणि वर्तन्ते वा तानि दुष्कर्माण्येव सततम् अवलम्बयन्तो वर्तन्ते। अधुनातनकाले आतङ्कवादिनः यावन्ति दुष्कर्माण्यवलम्बन्ते प्रपञ्चनाशाय कृते तादृक्कर्माण्येव अत्रत्य राक्षसांशे सञ्जातवन्तः अवलम्बयन्तो वर्तन्ते। अपि च ते इत्थमपि मन्यन्ते, असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकं। ते वदन्ति प्रपञ्चस्य कृते कारणीभूत ईश्वरो नामक एव नास्ति, न स्थास्यति, नासीत् इति कथयन्ति। अपि च विश्वासयिष्यन्ति सर्वजनान्। अपि च असत्यं यद्विद्यते वा अनाचरणीय विषयकम् अनाचरणीय असत्यं तमेव सुप्रसिद्धमिति प्रपञ्चे तदसत्यमेव दर्शयन्तैव वर्तन्ते सर्वेभ्यः सर्वेषां। पुनः किं करिष्यन्ति, प्रपञ्चाय कृते काम एव मुख्यकारणं। कामेन स्त्रीपुरुषयोः सम्भोग एव प्रपञ्चोत्पत्तये कृते प्रपञ्चोत्पत्तिं काम एव स्त्रीपुरुषयोः सम्भोग एव मुख्यकारणम् इति ते मन्यमानाः। इतर जनानपि एवमेव तेषां समीपं प्रति आकर्ष्य तानपि एवमेव विश्वासयिष्यन्ति। एवं प्रकारेण सर्वदैवमार्गं मलिनीभावयिष्यन्ति। के ते राक्षसांशे सञ्जातवन्तस्ते एव राक्षसांश नाम
राक्षसांश दुर्जनाः राक्षससदृशाः राक्षसाः एव प्रवृत्त्यापि राक्षसा एव अपि च स्वभावेनापि ते राक्षसा एव पुनः ते सर्वप्रकारेष्वपि राक्षसा एव समयाभावात् मुख्यान् वैशेषिकान् श्लोकान् एव अहम् सर्वान् उपदिशामि वदामि बोधयामि अपि च अनेकानि अस्वास्थ्यकारणानि अपि पुरस्कृत्य कारणैरपि अल्पतया एव अहं नाम वक्तुकामो भवामि। ते अनेकविध भ्रमेषु विद्यन्ते अनेकविध असत्य ऊहासु ते निमज्य उत्प्लवन्तो वर्तन्ते अपि च ते अन्यायेन धनमपि समुपार्जयन्ति तं मारयित्वा वा एतं मारयित्वा वा ते ईर्ष्या स्वभावेन इतरेषां धनमपि स्वाधीनीकरिष्यन्ति अपि च ते एवं प्रकारेणापि वर्तन्ते। एतस्मिन् प्रपञ्चे धनात् अन्यत् प्रयोजनकरं विषयं किमपि नास्ति इत्येवं प्रकारेण ते मन्यमानाः विद्यन्ते। धनमूलमिदं जगत् धनमेकमेव सर्वासां समस्यानां परिष्कर्तृ विद्यते। तस्मात् कारणात् धनमेव वयं आश्रितव्याः इति आश्रयेम इति चिन्तयन्तो विद्यन्ते। अन्ते ते इत्थमपि चिन्तयन्ति कथं नाम चिन्तामपरिमेयाञ्च प्रलयान्तामुपश्रिताः कामोपभोग परमाः एतावदिति निश्चिताः प्रलयजनयित्रीम् अनन्तां चिन्तां ते आश्रिताः भवन्ति मायया अपहृत ज्ञानिनोपि भवन्ति विनाशकारिणीं चिन्तां ते आश्रित्य चिन्तयैव ते अन्ते हताः भविष्यन्ति। एतस्मिन् प्रपञ्चे सर्वोत्कृष्ट सुखं किं नाम कामसम्प्राप्तिरेव इन्द्रिय लौल्य सुखं यद् विद्यते तदेव श्रेयस्करम् इति मन्यमानाः विद्यन्ते। अनेकचित्तविभ्रान्ताः मोहजाल समावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च। अनेक मानसिक भावाः तेषु विद्यन्ते मानसिक कल्लोल आलोचना रीतिरपि तेषु विद्यते अपि च भ्रान्ताः अपि भविष्यन्ति अर्थरहित आलोचना चिन्ताभिः काम भोगेषु वैलासिक क्रियास्वेव ते तेषां सर्वसमयं यापयन्तः तैर्भोगैरेव गृहीताः विद्यन्ते। अन्ते तादृश जीवनम् अवलम्बित कारणात् अधोगतिं सम्प्राप्य ते नरकमेव गमिष्यन्ति अपवित्र नरकमेव गमिष्यन्ति। तस्ते आत्मस्तम्भाविता दम्भमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकं ते आत्मज्ञानं नाम दूरीकृत्वा वर्तन्ते। आत्मज्ञानं दूरीकृत्वा अचेतन स्थितिमन्तः भविष्यन्ति। अन्ते तादृग्भिः नाम आलोचनैः जीवन्तः आगच्छन्तस्ते क्रमेण ते अचेतनाः भविष्यन्ति स्तब्धाः भविष्यन्ति अपि च दुरभिमानिनोपि भवन्ति। पुनः धनमदेन ते जीवन्तः इतरान् पीडयन्तः वर्तन्ते। ते एवं प्रकारेण सर्वान् जनान् पीडयित्वा नाम्ने कृते नाम आत्मप्रचाराय कृते एव साधारण फलापेक्षसहित
యజ్ఞయాగాది కర్మాణి కరిష్యంతి కృత్వా తేషాం నామ హేళా జీవితం ప్రదర్శయంతః వయం ఏతావత్ స్థాయిమంతః ఇది కథయంతి. ఇదమద్య మయా లబ్ధం ఇమం ప్రాప్స్యే మనోరథం ఇదమస్తిదమపి మే భవిష్యతి పునరుద్ధనం మమ సమీపే ఏతదస్తి అన్యదపి విద్యతే ఏతత్ సంప్రాప్తం అన్యవాంఛామపి ఏవం ప్రకారేణ అక్రమ మార్గేణ గత్వా అహం సఫలీకరిష్యామి ఉత్కృష్టం ధనం అహం లబ్ధ్వా అహం సర్వోన్నత ధనవాన్ భవిష్యామి ఇది చింతయంతి. అసౌ మయా హత శత్రుః హనిష్యే చాపరాణపి ఈశ్వరోహమహం భోగి సిద్ధోహం బలవాన్ సుఖీ అయం వైరి మమ హస్తే అద్య అమరత్ కిమర్థం నామ మమ పరాక్రమం ఉపయుజ్య తమ్ అమారయమహం సంహృతవానస్మి తేన సోమరత్ అపి చ అన్య శత్రు యః కోపి వర్తతే చేత్ సహ పరో వా అపరో వా భవతు సమీపస్థో వా దూరస్థో వా భవతు సోపి మమ హస్తే మర్తా ఏవ వర్తతే మ్రియతే మారయిష్యామి అహమేవ సర్వ ప్రపంచ నియంత నామ నియంతృరూప ఈశ్వరోస్మి సర్వ జగత్ సంచాలక ఈశ్వరోస్మి ఇత్తమేవ అహం ఇత్తమప్యస్మి సమస్త భోగమయోస్మి సర్వభోగాః మమ సమీపే వర్తంతే అహమేవ ఉత్కృష్టః అహమేవ బలవాన్ అహం ఇతర సర్వజన బలాని అహం నామ నాశయిత్వా మమ బలేన అహం శోభితాస్మి ఇది చింతయన్ విద్యతే. అపి చ అహమేవ సమధిక యజ్ఞాన్ కరిష్యామి అహమేవ దానకార్య ప్రవర్తకోస్మి ఏవమేవ అహమేవ బలాఢ్యః ఉత్కృష్టः ఇది తే చింతయంతः విద్యంతే. సమయాభావేన కతిపయ శ్లోకాన్ అహం న కథయన్ నామ న ప్రదర్శయన్ న శ్రావయన్ తేషాం శ్లోకానాం సారాంశమివ కథయన్ గమిష్యామి. అంతే కతిపయ ముఖ్య శ్లోకానాం సారాంశం రాగేణ కథయామి. అద్య పునః సర్వ ప్రాణిషు సంస్థితం దేవం మాం తే ద్విషంతో వర్తంతే సర్వ ప్రాణిషు దేవనామక ఏవ నాస్తి ఇది సర్వ ప్రాణినః ద్విషంతః సర్వ ప్రాణిషు స్థితం మాం తే పరాభావయంత ఏవ వర్తంతే. తాదృశ జనాః ఆసురజనాః ఆసురాంశే సంజాతవంతః ఏవం ప్రకారేణ మమ మార్గం విరుధ్య మాం అలక్ష్యీకృత్వా అహం ఈశ్వరో నామకः ఏవ వ్యర్థः ఇది నామ ఆలోచయంతः ఆలోచితారः రాక్షసాంశ సంజాతాः కిం భవిష్యంతి నామ తే ఆచరిత పాప జీవనస్య కృతే జీవనాత్ కీదృక్ ఫలం గత్వా అంతే కిం భవిష్యంతి నామకం ఇత్యాఖ్యం అంశం అహం వదామి. తే కిం భవిష్యంతి ఆసురీం యోనిమాపన్నాః మూఢా జన్మని మామాప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాంగతిం బుద్ధి కర్మానుసారిణి ఇది ప్రోక్త ప్రకారేణ ప్రస్తుత గత జన్మని తే ఆచరిత దౌర్భాగ్యకర పుణ్యేతర జీవన కారణాత్ అపి చ తే ప్రదర్శిత అర్థరహిత ఆనంత్య కిల్బిష దుష్ప్రభావాత్ తే అంతే ఆసురీం గమిష్యంతి నామ ఆసుర సంబద్ధ జనాః ఏ విద్యంతే వా తేషాం గర్భానేవ ఆశ్రిత్య తేషామేవ ఆసుర జనానామేవ సంతానతయా పునర్జన్మాని సంప్రాప్స్యంతి. సంప్రాప్త ఆసుర జన్మనః అనంతరమపి తత్సమంతరమపి ఆగామిని జన్మన్యపి ఆసుర జనానాం గర్భమేవ ఆశ్రిత్య పునః ఆసుర జన్మవంత ఏవ నామ సంప్రవర్తమానాః అగ్రే గమిష్యంతి. ఏవం ప్రకారేణ అనంతకాల పర్యంతం ఆసుర జన్మస్వేవ తే నామ విద్యమానాః వర్తంతే. పునః మాం న సంప్రాప్స్యంతి తే మమ సమీపం ప్రతి ఆగంతు కామాః అపి భవేయుః తదా మమ సమీపం ప్రతి ఆగచ్చత స్థానహం మధ్యేవ అవరుధ్య తే మమ సమీపం ప్రతి ఆయాంతి చేత్
मम समीपं प्रति तान् नागमयिष्यामि, आगन्तुम् अर्हता एव नास्ति इति अहं तान् अवरोधयन् पुनः पश्चादेव प्रेषयन् आसुरजनानां गर्भेष्वेव जन्मानि सम्प्राप्तुं पातयिष्यामि। तेषां गतिरितोपि अनन्तकालपर्यन्तम् अधोगतिरेव, सांसारिक आसुर जन्म सम्प्राप्तिरेव तेषां स्थितिर्विद्यते। पुनः आसुर स्थितितः नाम अस्मान् वयं विमोचयित्वा दैवी मार्गम् उपगम्य दैवं प्रोक्तप्रकारेण दैवमार्गम् अनुसृत्य उत्तमगतिं सम्प्राप्तुं वयम् अस्मान् वयमेव परिणामयित्वा दैवज्ञानं प्रति आगन्तव्याः, दैवज्ञानं प्रत्यागत्य दैवमार्गं वयम् आचरणे स्थापयित्वा दैवानुग्रहेण मोक्षं सम्प्राप्तुं किं कर्तव्याः नाम कथयामि। अत्र त्रिविधं नरकस्येदं द्वारं नाशनमहात्मनः, कामक्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत्, तस्मादेतत्त्रयं त्यजेत्। श्रेयस्कामः एकं विषयं सम्यक्तया तस्य दृष्टिं स्थापयित्वा श्रेयस्कामः अवगन्तव्यः। नरकाय कृते नरकद्वारं प्रति नरकमार्गं प्रति अस्मान् नेतॄन् नीत्वा गन्तॄन् त्रीन् दुष्टगुणान् वयं ज्ञातव्याः, वयमेव नैव, श्रेयस्कामः ज्ञातव्यो वर्तते। श्रेयस्कामः नरकं प्रति नीत्वा गन्तॄन् त्रीन् स्वभावान् श्रेयस्कामः सर्वप्रथमं तावदेव सर्वादावेव सः सुज्ञातव्यः। ते गुणाः के नाम नरकद्वारं प्रति नेतारः ते दुर्गुणाः के नाम क्रोधः, कामः, लोभः नाम क्रोधलोभ कामः एवं प्रकारेण इत्येते त्रयः गुणाः एव नरकं प्रति नेतारः गुणाः, नरकद्वारं प्रति नरकमार्गं प्रति नेतारो गुणाः। एतान् त्रीन् नाम अपद्वारसम्बद्ध गुणान् श्रेयस्कामः नाम मोक्षकामी ज्ञात्वा तान् गुणान् विहाय अग्रे गच्छति चेत् सः मोक्षं सम्प्राप्तुं सुसदर्हो भवति। तस्मात् कारणात् मोक्षतः अस्मान् दूरे पातयितॄन् एतान् दुस्वभावान् वयं परित्यक्तव्याः, श्रेयस्कामोऽपि परित्यक्तव्यः आत्मनः श्रेयसे कृते इति। एतैर्विमोहयत्येषः तमोद्वारैस्त्रिभिर्नरः। अन्ते क्षम्यतां, पादमेकं ददातु। तत्र वैशिष्ट्यं एतैर्विमोहयत्येषः तमोद्वारैस्त्रिभिर्नरः नाम आचरत्यात्मनः श्रेयः ततो याति पराङ्गतिं। तमोद्वाराणि यानि कानि नाम कामक्रोधलोभः, कामक्रोधलोभा एव तमोद्वाराणि इति कथ्यन्ते, नाम प्रतीयन्ते, संकीर्त्यन्ते, उच्यन्ते। एतानि त्रीणि द्वाराणि नाम कामक्रोधलोभः एते ये सन्ति वा, एतान् यो जनः परित्यक्ष्यति सः श्रेयस्कामी कैवल्य अर्हतावान् भविष्यति। पुनः सः एतानि त्रीणि द्वाराणि नो चेत् एतान् त्रीन् कामक्रोधलोभान् एतत् त्रीन् गुणान् सः परित्यजनानन्तरं सः आत्मज्ञानं सम्प्राप्स्यति। आत्मज्ञानः क्षमन्ताम् आत्मज्ञानम् उपगमनानन्तरं सम्प्राप्तेरनन्तरं सः योगमार्गेण गच्छति, श्रेयस्कामी भविष्यति। पराङ्गतिं नाम कैवल्यं मोक्षञ्च सः अवश्यम् उपगमिष्यति। उपगम्यात् एतस्मिन् विषये इत्युक्तौ सन्देहः एव कोऽपि नास्ति। पुनः अन्यविषयः
को नाम यशास्त्रविधिमुत्सृज्य वर्तते कामकारकः न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिं यो जनः अहं निर्दिष्ट शास्त्रं यदस्ति वा तच्छास्त्रं परित्यज्य तच्छास्त्रम् उल्लङ्घ्य शास्त्रमार्गः मम किमर्थम् अनावश्यकः एव इति चिन्तयन् यो मार्गः दैवमार्गं विरुध्य प्रवर्तते वा प्रचलिष्यति वा सः इन्द्रियलौल्यो भविष्यति, इन्द्रिय सुखैः लक्ष्यीभूतो भविष्यति। तस्मात् कारणात् सः ऐहिक प्रपञ्चे तात्विकसिद्धिं सः न सम्प्राप्स्यति, एवमेव लौकिकसिद्धिमपि न सम्प्राप्स्यति। अन्ते सः मोक्षं प्राप्तुं सर्वरीतिषु अनर्ह एव भविष्यति, मोक्षात् दूरी भविष्यति। तस्मात् कारणात् अहं सूचितमार्गम् अवलम्ब्य कोऽपि जनः मोक्षं सम्प्राप्तव्यो नाम अपि च सम्प्राप्तु कामो भवितव्या नाम सः अहं निर्दिष्ट शास्त्रविधानं सः अनुसृत्य एव आरम्भात् अन्त्यपर्यन्तं भवितव्यः। तथा वर्तते चेत् मम शास्त्रमार्ग अवलम्बी सो जन एव मोक्षं गमिष्यति, जन्म नैति अर्जुन पार्थ जानातु। तस्माच्च उपसंहारः तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि, ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। पार्थ शृणोतु, भवान् यत्र कुत्रापि सन्देहं गच्छति चेत् संदिग्धावस्थायां भवान् पतितो वर्तते चेत् एकं कार्यं करोतु। मोक्षविषये वा लौकिकव्यवहारेषु वा परन्तु एकं कार्यं करोतु। सन्देहो जायते चेत्, सन्देहः उदितो भवति चेत् भवतः तुभ्यं ते तव किं नाम तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ। एतत् कार्यम् एतदकार्यम् इति भवतः न ज्ञातं वर्तते चेत् अपि च कार्यमेतत् अकार्यमेतत् इति ज्ञातुं न शक्नोति चेत् भवान् एकं कार्यं कर्तव्यो वर्तते। भवता कार्यमेकं कर्तव्यं विद्यते। तत् किं नाम शास्त्रम् आश्रित्य शास्त्रसहायेन कर्तव्यकर्म एतत्, अकर्तव्यकार्यम् एतत् कर्म एतत् इति भवान् जानातु। शास्त्रं प्रोक्तप्रकारेण शास्त्रेण निर्दिष्टप्रकारेण भवान् समुचितं सत्कर्म निर्वाच्य तस्मिन् कर्मण्येव निमग्नो भवतु। तथा आचरितकारणात् वेदशास्त्राण्यपि प्रमाणानीव भवतः पुरस्तारे विद्यन्ते। पुरस्तारे संस्थितवन्ति तानि वेदशास्त्राण्यपि भवान् गृहीत्वा तेषाम् आधारेणापि युक्तायुक्त कर्माणि भवान् अवलम्बयतु। एवं प्रकारेण अवलम्बनेन भवान् उत्तमकार्यकर्ता भूत्वा उत्तमकार्याणि कर्तुमर्हसि। तेन उत्तमकार्याचरणेन दुर्लभां मोक्षगतिमपि सम्प्राप्नुयात्। एवं प्रकारेण अर्जुन तुभ्यं कृते त्वां प्रति दैवमार्गः दैवांश संजातवतां जीवनविधानम् अपि च आसुरांश मार्गः आसुरांशे संजातवतां जीवनविधानम् एवं प्रकारेण उभयोः जीवनविधाने मया सम्यक्तया उपदिष्टे स्तः, भवतः पुरस्तारे स्थापिते स्तः। तस्मात् कारणात् मया भवतः पुरस्तारे संस्थापिताभ्यां दैवासुर मार्गाभ्यां समुचितम् एकमेव दैवी मार्गमेव भवान् निर्वाच्य आश्रित्य कृतकृत्यो भूयात् भवान्, अपि च मोक्षमपि सम्प्राप्नुयात्, इतरैरपि मोक्षं गमयतु। अहं प्रोक्त दैवासुर मार्गं भवान् व्यापयित्वा इति परमेश्वरः अन्ते उपसंहारमपि प्रादात् अर्जुनाय कृते। अहम् अन्ते एकं विषयं निवेदयितुं कामो भवामि। भगवद्गीता अनन्ता प्रपञ्चम् एतावत् परिमाणवत् अस्ति इति वक्तुं शक्यते शास्त्रवेत्तृभिः अपि च ऋषिभिरपि। परन्तु भगवद्गीता एतावत् अस्ति,
ఏతావతి స్థితిమతి ఏతావత్ పరిణామవతి ఇది వక్తుం కోపి నా శక్నువత్ న శక్ష్యతి. పరమేశ్వరः శ్రీకృష్ణ ఏవ అనంతः వాసుదేవ అనంతः వాసుదేవ సంబద్ధ జ్ఞానదాయిని భగవద్గీత ఇతోపి కథం భవితవ్య కథం వర్తతే వా భవంత ఏవ నామ తత్వజ్ఞాः చింతయంతు. అనంత ఈశ్వర శ్రీకృష్ణ ఇవ భగవద్గీత అపి సుమహత్యాంత ఏవ విద్యతే. భగవద్గీత సాక్షాత్ విష్ణుదేవస్య రూపమేవ. ఉదాహరణ గీతామాహాత్మ్యే ధరాదేవీం భూదేవీం ఉద్దిశ్య శ్రీకృష్ణ ఏవ స్వయం కథయత్. గీతా మే పరమా విద్యా గీతా మే చోత్తమం గృహం గీతా జ్ఞానముపాహృత్య త్రీన్ లోకాన్ పాలయామ్యహం. భూదేవే ధరణే శృణోతు భగవద్గీతా ఏవ మమ అభీష్ట విద్యా అస్తి. అహం సర్వ ప్రపంచం చాలయితుం ఉపకర్త్రి అభీష్ట విద్యా అస్తి. మహ్యం కృతేపి మాం ప్రత్యపి మమాపి తయా భగవద్గీతయ ఏవ అహం సర్వ బ్రహ్మాండాన్ చాలయామి. పునః గీతా ఏవ మమ ఉత్తమ నివాస గృహం. అహం కుత్ర వా ఆలయేషు వా హృదయేషు వా నామ తపస్విషు వా యోగిషు వా నాస్మి. పూర్విక గీతాయామేవ అస్మి. గీతా ఏవ మమ నివాసः. పునః గీతా జ్ఞానేనైవ అహం త్రీన్ లోకానేవ నైవ సర్వబ్రహ్మాండాన్ అహం నామ పరిపాలయామి ప్రవర్తయే చ. పునః గీతా సుగీతా కర్తవ్య కిమన్యై శాస్త్ర విస్తరైః యా స్వయం పద్మనాభస్య విష్ణోర్వక్త్రాద్ వినిసృత. ఏషా భగవద్గీతా అసాధారణ. కథం నామ భగవాన్ పరమేశ్వరः విష్ణుదేవः अस्ति. తస్య ముఖ పద్మతః నామ విసృత ఏవ ఏషా భగవద్గీత. अपि च భగవద్గీత సర్వజనైః సుగీతా భవితవ్యా నామ పఠితవ్యా విద్యేత పఠితాపి విద్యేత సర్వజనైః. నామ భగవద్గీత జ్ఞానం సంప్రాప్తవ్యాः. భగవద్గీత సర్వ వేదశాస్త్ర జ్ఞానమయా విద్యతే. సర్వశాస్త్ర జ్ఞానమయాం భగవద్గీతాం ఆశ్రిత్య తాం గ్రంథమేవ అధికృత్య పఠతి చేత్ తస్యాః గీతాయాः పఠనేన ఇతర వేదశాస్త్రైः ఆవశ్యకత ఏవ న వర్తతే. కిమపి కార్యం న వర్తతే. వేదశాస్త్ర సారాంశ సర్వోపి గీతాయామేవ నిక్షిప్తో విద్యతే భగవతా శ్రీకృష్ణేన. సర్వ వేదేభ్యः ఆరభ్య అద్యతన లౌకిక కావ్య గ్రంథ పర్యంతం సంస్థిత సర్వ త్రైకాలికీ గ్రంథానాం ఔపదేశిక తత్వసారాంశ సర్వోపి భగవద్గీతాయామేవ మిశ్రితో వర్తతే. తస్మాత్ కారణాత్ త్రైకాలికి సర్వగ్రంథ సారాంశమయాం భగవద్గీతాం ఏకాం గృహీత్వా తాం గ్రంథం పఠతి చేత్ తస్యాః గీతాయాः అధ్యయనేన ముక్తిరేవ జాయతే. పుణ్యం నైవ సాక్షాన్ ముక్తిరేవ జాయతే. పుణ్యాత్ సమధిక అతిశ్రేష్టతమ ముక్తిరేవ సర్వైర్జనైరపి గమ్యతే సంప్రాప్యతే. అపి చ అంతే అన్య విషయः ఏకः. పునః భగవద్గీతాయాం అనేకవిధ యోగాः अपि ప్రోక్తాः విద్యంతే. సాంఖ్యయోగ విద్యతే సాంఖ్యానాం కృతే, కర్మయోగేభ్యः కృతే కర్మయోగः, एवं प्रकारेण ज्ञानयोगेभ्यः कृते ज्ञानयोगः. अपि च विज्ञानिनः कर्मसन्न्यासिनो वर्तते चेत् कर्मसन्न्यासयोगः. एवमेव सर्वविध तत्व मार्गावलम्बकानां कृते सार्वविध्य भक्तिमार्गाः विविध अध्यायानां रूपेण भगवद्गीतायां वर्तते. नाम ज्ञानं वर्तते. अपि च सार्वत्रिक ज्ञानं सर्वजन संबद्धं ज्ञानं वर्तते. वैविध्य जनानां संबद्धं सार्वत्रिकं ज्ञानम् उपलब्धं भवति. इतोपि अन्ते एक विषयः गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च प्रतिदिनं यः प्राणायामाचारी वर्तते एवमेव गीताध्ययन रतो वर्तते तादृग्जनस्य गतजन्मनि नाम गतजन्म स्वाचरित
दुष्कृतानि अपि न वर्तन्ते, किल्बिषाः अपि न वर्तन्ते। एवं प्रकारेण प्रस्तुत जन्म अपि पवित्रीभूतं विद्यते। गीता सहकारेण मोक्षं सम्प्राप्तुं शक्यते। एवं प्रकारेण विद्यते। भगवद्गीताम् अध्ययनेन शास्त्रसाङ्केतिकज्ञानमपि लभ्यते। एवं प्रकारेण तात्विकविज्ञानं लभ्यते। क्षत्रियविधानं नाम राजकीयविज्ञानं, राजनीतिविज्ञानमपि लभ्यते। अपि च आहारविज्ञानं लभ्यते। मेडिकल सैन्स विज्ञानं यद् विद्यते तदपि लभ्यते। एवं प्रकारेण अणुविज्ञानं विद्यते, आटम बाम्ब विज्ञानं तदपि विद्यते। कथं नाम कवीं पुराणमनुशासितारम् अनोरणीयां सुमनस्मरेभ्यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्। एतस्मिन् श्लोके तत्त्वविदः योगिनः विषयेन सह अणुबाम्ब विज्ञानं, न्यूक्लियर वेपन विज्ञानम् अनोरणीयां सुमनस्मरेभ्यः इति अणुतत्त्वमपि सम्यक्तया प्रतिपादितमस्ति। इंदिरा गांधी महोदयापि एतं श्लोकं पठित्वा भगवद्गीतायाम् अणुबाम्ब अणुविस्फोटक विज्ञानमपि भगवता श्रीकृष्णेन प्रोक्तमस्ति वा? इतः पूर्वं भारतदेशं शास्त्रसाङ्केतिकविज्ञाने एतावान् अग्रगामि देशो वा इति सा एव आश्चर्यं सम्प्रपेदिरे यदा कदा वा। अपि च न आहारविषयम् अधिकृत्यापि सप्तदशोऽध्याये प्रोक्तोऽस्ति। सात्विकाहारः एवं राजसाहारः एवं तामसाहारः एवं इत्यपि मेडिकल सैन्स अपि तत्र सम्यक्तया तच्छास्त्रमपि प्रोक्तं विद्यते। इदानीं मम किञ्चिदिव अस्वास्थ्य कारणात् अपि च न उपसंहारमेव प्रददामि। मम अस्वास्थ्य कारणात् अपि च श्लोकान् सम्यक्तया अहं गायने कृतकृत्यः नाभवम्। अपि च संस्कृतभाषायां विषयं विश्लेषणेपि नाम बोधनेपि किञ्चिदिव अहम् असौकर्यमेव सम्प्राप्नुवम्। भाषा प्रयोगविषये वा शास्त्रविषय उद्दीपने वा भगवद्गीताम् अधिकृत्य विषयान् सम्यक्तया भवतां सर्वेषां पुरस्तारे अग्रे स्थापने वा अहम् अनाचरणीय दोषं यं कमपि अहम् आचरितवान् भवति चेत् मम दोषानपि भवन्तः दयया क्षमन्ताम् इति प्रार्थये। एतादृक् अवकाशं मह्यं कृते प्रदापितवन्तः GS संस्था पक्षतः मह्यं कृते एतावन्तं सुमहान्तम् अवकाशं प्रादापयन् 95 न्यूस् चैनल प्रसार विभाग अधिकारिणोपि मयि दयया सोदरभावेन एतादृक् सुमहान्तम् अवकाशम् अजनयन् नाम पर्यकल्पयन् चर्चा गोष्ठीं प्रति माम् अत्र आहूय आगमयित्वा स्वागतीकृत्यापि एक वक्तृत्वेन मां सर्वेषां जनानां परिचयीकृतवन्तः इत्येतस्मै एवं प्रकारेण एतावद्भ्यः सर्वमहद्भ्यः विषयेभ्यः कृते अहं नमस्कारपूर्वकं कार्तज्ञं प्रकटयन् अहं विरामं स्वीकरोमि। इतोपि अन्येकस्मिन् सुसमये संस्कृतशास्त्राणि अधिकृत्य विषयान् समर्थतया अहं नाम समर्पयितुम् आगमिष्यामि इति पुनरागमनाय कृते विरामं स्वीकरोमि। ओम सर्वे जनाः सुखिनो भवन्तु, सर्वे सन्मङ्गलानि सन्तु, असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मा अमृतङ्गमय। ओम शान्ति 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 शान्तिः। हरि ओम तत्सत्। इदानीं महोदय भगवद्गीता पठनेन श्रवणेन वयं धर्मरक्षण कथं कर्तुं शक्नुमः इति मम प्रश्नः। गीतायाः पठनेन श्रवणेन धर्मरक्षण कथं सम्भवति? गीता पठनेन धर्मरक्षण अवश्यं सुसम्भवा एव भवति। कथं नाम भगवद्गीतायाम् एकः धर्मः
परिगणितोऽस्ति भगवता श्रीकृष्णेन। किं तन्नाम हत्वा वा प्राप्स्यसे स्वर्गं जित्वा वा भोक्ष्यसे महिं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। अत्र अर्जुनं प्रत्येव वदति श्रीकृष्णः, भक्त अर्जुन शृणोतु, भवान् युद्धं कृत्वा युद्धे विजयी भवति चेत् राज्यं गमिष्यति, युद्धे शत्रूणां हस्ते मृतो भवति चेत् स्वर्गं गमिष्यति इत्यपि अत्र अवदत्। एतं विषयम् आलक्ष्य भवान् युद्धं कर्तुमेव अग्रे आगच्छतु इति अर्जुनं प्रति अवदत्। एतस्य श्लोकस्य विषयमेव आधारीकृत्य एकं कार्यं कर्तुं शक्यते। अद्यतनकालेपि वयम् अस्माकं देशरक्षणाय कृते धार्मिक भारतदेशं सुरक्षितमपि सैनिकाः वयं देश परिपालनाधिकारिणो वयं श्लोकधर्मम् अवलम्बयति चेत् अस्माकं देशम् इतरशत्रुदेशेभ्यः रक्षितुं शक्ष्यामः। अपि च तथा अस्माकं देशं वयं शत्रुभ्यः सुरक्ष्या युद्धविधानम् अवलम्ब्य सुरक्ष्या वयं देशं नाम सुरक्षितवन्त एव भवन्ति चेत् सुरक्षितदेशे वयं सुखेन जीवितुमपि शक्ष्यामः खलु अर्जुन इव। धन्यवादः महोदय। इदानीं भगवद्गीतायां भक्तियोगः, ज्ञानयोगः, कर्मयोगः एतत् विषयम् अधिकृत्य भवतः प्रवचनं प्रदीयते। एतस्मिन् प्रपञ्चे सर्वे जनाः ज्ञानमपि अवलम्बयन्ति, कर्माचरणं परित्यज्य ज्ञानमार्गेणैव परमेश्वरं वयं सम्प्राप्स्यामः इति कतिपये योगिनः चिन्तयिष्यन्ति। तादृक् जनाः ज्ञानमेव अवलम्ब्य परमेश्वरसम्बद्ध नाम पारमार्थिक ज्ञानमेव अवलम्ब्य ते मोक्षं सम्प्राप्नुवन्ति। कथं नाम न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। एतस्मिन् प्रपञ्चे ज्ञानसम वस्तुवेव किमपि न वर्तते, ज्ञानसम विषये एव कोऽपि न वर्तते। ज्ञानमेव आश्रयते चेत् नाम ज्ञानमेव अवलम्बयते चेत् सेवते चेत् ज्ञानयोगी सः अवश्यं गच्छता कालेन कालक्रमेण ज्ञानप्राशस्त्यं सः ज्ञातुं शक्ष्यति। ज्ञान आगमनानन्तरं स एव नाम कैवल्यवान् भवति। अपि च सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। नाम भवबन्धेषु नाम खेदन्तः जनाः ये सन्ति वा ते सर्वे तेषां कर्माणि सर्वाण्यपि तेषां ईश्वरीयज्ञानेनैव समापयित्वा कर्मरहिताः भूयासुः अन्ते मोक्षं गमिष्यन्ति कर्मराहित्यानन्तरम्। अपि च भक्तियोगेन ज्ञानयोगम् अवलम्बयितुं ये न शक्नुवन्ति वा तेषां सुलभोपायः कः? नाम अविद्यावन्तः वर्तन्ते, वेदाध्ययनेतराः वर्तन्ते, तेषां परिस्थितिः कथं? ते शास्त्रज्ञानं न सम्प्राप्नुवन्ति, ज्ञानयोगिनो न भवन्ति। ज्ञानयोगिनो ते भवितव्या नाम तेषां शास्त्रविज्ञानं शास्त्राध्ययनम् आवश्यकमेव वर्तते। तदातन समये साधारणजनाः विज्ञान अभावे विज्ञानं विना मोक्षं ते सम्प्राप्तुम् अवकाशोऽस्ति। गजेन्द्र इव प्रह्लाद इव भक्तियोगो वर्तते। भक्तियोगेन मोक्षं ते सम्प्राप्तुं शक्यते। मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेता स्तेमे युक्ततमामताः। 12 अध्याये भक्तियोगो नाम अध्यायः अयम्। एतस्मिन् अध्याये श्रीकृष्णः वदत् भक्तियोगेनापि मां सम्प्राप्तुं शक्यते। परया श्रद्धया निरन्तरं ये माम् उपासन्ते वा तेपि निश्चलमनस्काः सन्तः ते तद्भक्तियोगेनापि मां ते अवश्यं सम्प्राप्स्यन्ति इति अवदत्। कर्मयोगो वर्तते। कतिपय जनानां ज्ञानयोगोपि असाध्य एव वर्तते, अपि च भक्तियोगोपि असाध्य एव वर्तते। तादृशजनेभ्यः कृते ईश्वरेण कोऽपि अवकाशः प्रदत्तोऽस्ति वा? नाम श्रीकृष्ण भगवता अवश्यं अवकाशः प्रदत्त एव अस्ति। इदानीं धन्यवादसमर्पणं कर्तुं डाक्टर् राजेन्द्र प्रसाद महोदयं तानहम् अत्र आह्वयामि, सविनयं प्रार्थये। धन्यवादसमर्पणं वक्तुम् अस्य कार्यक्रमस्य वैशिष्ट्यं महान् आनन्दः। वस्तुतः भवन्तः सर्वेपि जानन्ति एव 95 न्यूस् सर्वदापि संस्कृत भाषिणः लोके सर्वत्रापि तेलङ्गानाराज्ये गृहे गृहे समाजे सर्वासु अपि जिल्लासु सर्वेषु अपि प्रदेशेषु
संस्कृत आचार्याः वर्तन्ते, तत्र संस्कृतभाषमानः वर्तन्ते। अतः संस्कृतसम्भाषणमाध्यमेन अयं कार्यक्रमः दिग्विजयः भवतु। भगवद्गीता वैशिष्ट्यमहोदयः अत्र आगत्य संस्कृतेन उक्तवान् आसीत्, संस्कृतश्लोकं पठितवान्, श्लोकस्य व्याख्यानं यदस्ति तत् सरलसंस्कृतेन सम्यक्तया उद्बोधितवान्, प्रेरितवान् आसीत्। अतः 95 न्यूस् पक्षतः एवमेव GSF ग्लोबल संस्कृत फोरम पक्षतः महोदयाय वयं कार्तज्ञं व्याहरामः। महोदय उत्तमान् विषयान् सर्वमपि बोधयित्वा छात्रान् प्रेरितवन्तः, अस्मान् प्रेरितवन्तः। मुख्यतया आधुनिककाले भगवद्गीता श्लोकान् पठित्वा तेषां व्याख्यानं संस्कृतेन कृतवान् इत्युक्ते असामान्यविषयः नास्ति, सामान्यविषयः नास्ति। एकं संस्कृतं श्लोकं पठति, तस्य श्लोकस्य भावं तात्पर्यं संस्कृतेन उक्तवान् इत्युक्ते आधुनिककाले अङ्गुलिगणीयाः वर्तन्ते। तादृशेषु अङ्गुलिगणीयजनेषु अयं महोदयः अन्यतमः वर्तते। अस्माकं 95 न्यूस् GSF पक्षतः महोदयं पुनरेकवारं कार्तज्ञं व्याहरामि। एवं च डॉक्टर सुरेश वर्यः अस्य तेलङ्गानाराज्यस्य GSF पक्षतः कन्वीनर् अस्ति। अयं महोदयः अपि संस्कृतसम्भाषण प्रेरकः, एवं संस्कृतसम्भाषणं गृहे गृहे समाजे सर्वत्र राराजमानं भवतु संस्कृतसम्भाषणमिति सर्वदा सङ्कल्पयति, आशयति। अतः वयं सर्वेपि भारतीयाः आङ्ग्लभाषा इव, तेलुगुभाषा इव, हिन्दीभाषा इव संस्कृतेनापि विविधानपि विषयान् सम्यक्तया प्रकाशयेम, वदेम, तदा संस्कृतभाषा जीवद्भाषारूपेण गृहे गृहे विलसति इति अहं समयं निवेदयामि। पूर्वमेकवारं एतेभ्यः सर्वेभ्यः अपि कार्तज्ञं उक्त्वा अयं कार्यक्रमः अत्रैव स्थगितः पठति। पूर्वमेकवारं शान्तिमन्त्रं पठित्वा वयं कार्यक्रमम् अत्रैव वयं समापयेम। ओम धर्मस्य विजयोस्तु अधर्मस्य नाशोस्तु प्राणिषु सद्भावमस्तु विश्वस्य कल्याणमस्तु संस्कृतस्य अभिवृद्धिरस्तु वेदस्य अभिवृद्धिरस्तु सर्वे जनाः सुखिनो भवन्तु लोकाः समस्ता सुखिनो भवन्तु। ओम द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिः आपः शान्तिः ओषधयः शान्तिः वनस्पतयः शान्तिः विश्वे देवाः शान्तिः ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ओम शांति शांति शांति। ओम स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। धर्मो रक्षति रक्षितः। जयतु संस्कृतं जयतु भारतं। धन्यवादाः सर्वेभ्यः।